श्रीगणेशाय नमः। श्रीलक्ष्मीनारायणाभ्यां नमः। अथ श्रीलक्ष्मीनारायणस्तोत्रम्। ॐ सत्यव्रते क्षेत्रललामभूतो वाहासरत्तिरविराजमानः मखिप्रकृष्टो यरसाणि पालै नारायणो यत् विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परिभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीयाः आचार्यवर्या जगते प्रसिद्धाः सत्सम्प्रदाया वनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदि भोग्ये जाने गृहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्टमिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रे जकने प्रविष्टाः द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ते तुष्टे त्वमिहासि भूत्यै नारायणं त्वं रमया समेतः प्राचीं दिसंवेक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थलीं चापि विभाति सुस्था ततोऽभिजाता वसतो गृहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव कञ्चुत्तराच्चोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल यायजूकैः अत्रन्ववायान्वयवेद्वदग्र्यैः सुस्वध्वरैरध्वरवेदिदीप्रैः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसैः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तो गृहारो यरसाणिपालैः इति श्रीलक्ष्मीनारायणस्तोत्रम्। ॐ श्रीविष्णवे नमः। अथ श्रीविष्णुस्तोत्रम्। शुक उवाच जगद्बीजस्वरूपाय पूर्णाय निवृतात्मने हरये वासुकिस्थाय श्वेतद्वीपनिवासिने हंसाय मत्स्यरूपाय वाराहतनुधारिणे नृसिंहाय ध्रुवेज्याय सांख्ययोगेश्वराय च चतुःसनाय कूर्माय पृथवे स्वसुखात्मने नाभेयाय जगद्धात्रे विधात्रेऽन्तकराय च भार्गवेन्द्राय रामाय राघवाय पराय च कृष्णाय वेदकर्त्रे च बुद्धकल्किस्वरूपिणे चतुर्व्यूहाय वेद्याय ध्येयाय परमात्मने नरनारायणाख्याय शिपिविष्टाय विष्णवे ऋतद्धाम्ने विधाम्ने च सुपर्णाय स्वरोचिसे ऋभवे सुब्रताख्याय सुधाम्ने चाजिताय च विश्वरूपाय विश्वाय सृष्टिस्थित्यन्तकारिणे
यज्ञाय यज्ञभोक्त्रे च स्थविष्ठायाणवेर्थिने आदित्यसोमनेत्राय सह ओजो बलाय च ईज्याय साक्षिणे जाय बहुर्षीर्षाङ्घ्रिवाहवे श्रीशाय श्रीनिवासाय भक्तिवस्याय सार्ङ्गिणे अष्टप्रवृत्त्यधीशाय ब्रह्मणेऽनन्तशक्तये बृहदारण्यवेद्याय ऋषिकेशाय वेधसे पुण्डरीकनिभाख्याय क्षेत्रज्ञाय विभासिने गोविन्दाय जगत्कर्त्रे जगन्नाथाय योगिने सत्याय सत्यसन्धाय वैकुण्ठायाच्युताय च अधोक्षजाय धर्माय वामनाय त्रिधातवे घृतार्चिसे विष्णवे ते अनन्ताय कपिलाय च विरञ्चये त्रिककुदे ऋग्जजुःसामरूपिणे एकशृङ्गाय च शुचिः स्रवसे शान्तयोनये वृषाकपयरिद्धाय प्रभवे विश्वकर्मणे भूर्भुवः स्वः स्वरूपाय दैत्याग्ने निर्गुणाय च निरञ्जनाय नित्याय अव्ययायाक्षराय च नमस्ते पाहि मामीश शरणागतवत्सल इति स्तुतः स भगवान् शङ्खचक्रगदाधरः आरणेयमुवाचेदं वृषं प्रणतवत्सलः इति श्रीविष्णुस्तोत्रम् श्रीविष्णवे नमः। अथ श्री बृहस्पतिस्तोत्रम् विनियोगः। अस्य श्री बृहस्पतिस्तोत्रस्य ग्रत्समदर्शिः अनुष्टुप्छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं पाठे विनियोगः। अथ स्तोत्रम् ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमङ्गलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेतु वर्षशतं मर्त्यः पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडासन्तिर्भवेत् गुरोः इति बृहस्पतिस्तोत्रम् श्रीबृहस्पतये नमः। अथ श्री लक्ष्मीनारायणस्तोत्रम् ॐ सत्यव्रते क्षेत्रललामभूतो वाहासरत्तिरविराजमानः मखिप्रकृष्टो यरसाणि पालै नारायणो यत् विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परिभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीयाः आचार्यवर्या जगते प्रसिद्धाः सत्सम्प्रदायावनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदि भोग्ये जाने गृहारे तव भाग्यमेतत्
इष्टार्थसिद्ध्यै भवतोपदिष्टमिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम्। आत्रेयगोत्रे जकने प्रविष्टाः द्विजाद्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ते तुष्टे त्वमिहासि भूत्यै। नारायणं त्वं रमया समेतः प्राचीं दिसंवेक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्ष्यसे किम्। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थलीं चापि विभाति सुस्था ततोऽभिजाता वसतो गृहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव। कञ्चुत्तराच्चोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल यायजूकैः अत्रन्ववायान्वयवेद्वदग्र्यैः सुस्वध्वरैरध्वरवेदिदीप्रैः श्रीवादिहंसाम्बुदसूरिवर्य वंसावतंसैः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तो गृहारो यरसाणिपालैः इति श्री लक्ष्मीनारायणस्तोत्रम्। ॐ श्री विष्णवे नमः। अथ श्री विष्णुस्तोत्रम्। सुक उवाच जगद्बीजस्वरूपाय पूर्णाय निवृतात्मने हरये वासुकिस्थाय श्वेतद्वीपनिवासिने हंसाय मत्स्यरूपाय वाराहतनुधारिणे नृसिंहाय ध्रुवेज्याय सांख्ययोगेश्वराय च चतुःसनाय कूर्माय पृथवे स्वसुखात्मने नाभेयाय जगद्धात्रे विधात्रेऽन्तकराय च भार्गवेन्द्राय रामाय राघवाय पराय च कृष्णाय वेदकर्त्रे च बुद्धकल्किस्वरूपिणे चतुर्व्यूहाय वेद्याय ध्येयाय परमात्मने नरनारायणाख्याय सिपिविष्टाय विष्णवे ऋतद्धाम्ने विधाम्ने च सुपर्णाय स्वरोचिसे ऋभवे सुब्रताख्याय सुधाम्ने चाजिताय च विश्वरूपाय विश्वाय सृष्टिस्थित्यन्तकारिणे यज्ञाय यज्ञभोक्त्रे च स्थविष्ठायाणवेऽर्थिने आदित्यसोमनेत्राय सह ओजोबलाय च ईज्याय साक्षिणेजाय बहुर्षीर्षाङ्घ्रिवाहवे श्रीशाय श्रीनिवासाय भक्तिवस्याय सार्ङ्गिणे अष्टप्रवृत्त्यधीशाय ब्रह्मणेऽनन्तशक्तये बृहदारण्यवेद्याय ऋषिकेशाय वेधसे पुण्डरीकनिभाख्याय क्षेत्रज्ञाय विभासिने गोविन्दाय जगत्कर्त्रे जगन्नाथाय योगिने सत्याय सत्यसन्धाय वैकुण्ठायाच्युताय च अधोक्षजाय धर्माय वामनाय त्रिधातवे घृतार्चिसे विष्णवे ते अनन्ताय कपिलाय च विरञ्चये त्रिककुदे ऋग्जजुःसामरूपिणे एकशृङ्गाय च शुचिः स्रवसे शान्तयोनये वृषाकपयरिद्धाय प्रभवे विश्वकर्मणे भूर्भुवः स्वः स्वरूपाय दैत्याग्ने निर्गुणाय च निरञ्जनाय नित्याय हव्ययायाक्षराय च नमस्ते पाहि मामीश शरणागतवत्सल
इति स्तुतः स भगवान् शङ्खचक्रगदाधरः आरणेयमुवाचेदं वृषं प्रणतवत्सलः इति श्रीविष्णुस्तोत्रम्। श्रीविष्णवे नमः। अथ श्रीबृहस्पतिस्तोत्रम्। विनियोगः। अस्य श्रीबृहस्पतिस्तोत्रस्य ग्रत्समदर्शिः अनुष्टुप्छन्दः। बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं पाठे विनियोगः। अथ स्तोत्रम्। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमङ्गलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेतु वर्षशतं मर्त्यः पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडासन्तिर्भवेत् गुरोः इति बृहस्पतिस्तोत्रम्। श्रीबृहस्पतये नमः। अथ श्रीलक्ष्मीनारायणस्तोत्रम्। ॐ सत्यव्रते क्षेत्रललामभूतो वाहासरत्तीरविराजमानः मखिप्रकृष्टो यरसाणि पालै नारायणो यद्विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परिभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीयाः आचार्यवर्या जगते प्रसिद्धाः सत्सम्प्रदायावनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदि भोग्ये जाने गृहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्टमिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रे जकने प्रविष्टाः द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ते तुष्टे त्वमिहासि भूत्यै नारायणं त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थलीं चापि विभाति सुस्था ततोऽभिजाता वसतो गृहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव कञ्चुत्तराच्चोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल यायजूकैः अत्रन्ववायान्वयवेद्वदग्र्यैः सुस्वध्वरैरध्वरवेदिदीप्रैः श्रीवादिहंसाम्बुदसूरिवर्य
वंसावतंसैः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तो गृहारो यरसाणिपालैः इति श्री लक्ष्मीनारायणस्तोत्रम्। ॐ श्रीविष्णवे नमः। अथ श्री विष्णुस्तोत्रम्। शुक उवाच जगद्बीजस्वरूपाय पूर्णाय निवृतात्मने हरये वासुकिस्थाय श्वेतद्वीपनिवासिने हंसाय मत्स्यरूपाय वाराहतनुधारिणे नृसिंहाय ध्रुवेज्याय सांख्ययोगेश्वराय च चतुःसनाय कूर्माय पृथवे स्वसुखात्मने नाभेयाय जगद्धात्रे विधात्रेऽन्तकराय च भार्गवेन्द्राय रामाय राघवाय पराय च कृष्णाय वेदकर्त्रे च बुद्धकल्किस्वरूपिणे चतुर्व्यूहाय वेद्याय ध्येयाय परमात्मने नरनारायणाख्याय सिपिविष्टाय विष्णवे ऋतद्धाम्ने विधाम्ने च सुपर्णाय स्वरोचिसे ऋभवे सुब्रताख्याय सुधाम्ने चाजिताय च विश्वरूपाय विश्वाय सृष्टिस्थित्यन्तकारिणे यज्ञाय यज्ञभोक्त्रे च स्थविष्ठायाणवेर्थिने आदित्यसोमनेत्राय सह ओजोबलाय च ईज्याय साक्षिणेजाय बहुर्षीर्षाङ्घ्रिवाहवे श्रीशाय श्रीनिवासाय भक्तिवस्याय सार्ङ्गिणे अष्टप्रवृत्त्यधीशाय ब्रह्मणेऽनन्तशक्तये बृहदारण्यवेद्याय ऋषिकेशाय वेधसे पुण्डरीकनिभाख्याय क्षेत्रज्ञाय विभासिने गोविन्दाय जगत्कर्त्रे जगन्नाथाय योगिने सत्याय सत्यसन्धाय वैकुण्ठायाच्युताय च अधोक्षजाय धर्माय वामनाय त्रिधातवे घृतार्चिसे विष्णवे ते अनन्ताय कपिलाय च विरञ्चये त्रिककुदे ऋग्जजुःसामरूपिणे एकशृङ्गाय च शुचिः स्रवसे शान्तयोनये वृषाकपयरिद्धाय प्रभवे विश्वकर्मणे भूर्भुवः स्वः स्वरूपाय दैत्याग्ने निर्गुणाय च निरञ्जनाय नित्याय हव्ययायाक्षराय च नमस्ते पाहि मामीश शरणागतवत्सल इति स्तुतः स भगवान् शङ्खचक्रगदाधरः आरणेयमुवाचेदं वृषं प्रणतवत्सलः इति श्री विष्णुस्तोत्रम्। श्रीविष्णवे नमः। अथ श्री बृहस्पतिस्तोत्रम्। विनियोगः। अस्य श्री बृहस्पतिस्तोत्रस्य ग्रत्समदर्शिः अनुष्टुप्छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं पाठे विनियोगः। अथ स्तोत्रम्। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमङ्गलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेतु वर्षशतं मर्त्यः पापं नश्यति
यः पूजयेद् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडासन्तिर्भवेत् गुरोः इति बृहस्पतिस्तोत्रम्। श्रीबृहस्पतये नमः। अथ श्री लक्ष्मीनारायणस्तोत्रम्। ॐ सत्यव्रते क्षेत्रललामभूतो वाहासरत्तिरविराजमानः मखिप्रकृष्टो यरसाणि पालै नारायणो यद्विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परिभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीयाः आचार्यवर्या जगते प्रसिद्धाः सत्सम्प्रदायावनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदि भोग्ये जाने गृहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्टमिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रे जकने प्रविष्टाः द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ते तुष्टे त्वमिहासि भूत्यै नारायणं त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्ष्यसे किम् यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थलीं चापि विभाति सुस्था ततोऽभिजाता वसतो गृहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव कञ्चुत्तराच्चोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल यायजूकैः अत्रन्ववायान्वयवेद्वदग्र्यैः सुस्वध्वरैरध्वरवेदिदीप्रैः श्रीवादिहंसाम्बुदसूरिवर्य वंशावतंसैः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तो गृहारो यरसाणि पालैः इति श्री लक्ष्मीनारायणस्तोत्रम्। ॐ श्रीविष्णवे नमः। अथ श्री विष्णुस्तोत्रम्। शुक उवाच जगद्बीजस्वरूपाय पूर्णाय निवृतात्मने हरये वासुकिस्थाय श्वेतद्वीपनिवासिने हंसाय मत्स्यरूपाय वाराहतनुधारिणे नृसिंहाय ध्रुवेज्याय सांख्ययोगेश्वराय च चतुःसनाय कूर्माय पृथवे स्वसुखात्मने नाभेयाय जगद्धात्रे विधात्रेऽन्तकराय च भार्गवेन्द्राय रामाय राघवाय पराय च कृष्णाय वेदकर्त्रे च बुद्धकल्किस्वरूपिणे चतुर्व्यूहाय वेद्याय ध्येयाय परमात्मने नरनारायणाख्याय शिपिविष्टाय विष्णवे ऋतद्धाम्ने विधाम्ने च
सुपर्णाय स्वरोचिसे ऋभवे सुब्रताख्याय सुधाम्ने चाजिताय च विश्वरूपाय विश्वाय सृष्टिस्थित्यन्तकारिणे यज्ञाय यज्ञभोक्त्रे च स्थविष्ठायाणवेऽर्थिने आदित्यसोमनेत्राय सह ओजोबलाय च ईज्याय साक्षिणेजाय बहुर्षीर्षाङ्घ्रिवाहवे श्रीशाय श्रीनिवासाय भक्तिवस्याय सार्ङ्गिणे अष्टप्रवृत्त्यधीशाय ब्रह्मणेऽनन्तशक्तये बृहदारण्यवेद्याय ऋषिकेशाय वेधसे पुण्डरीकनिभाख्याय क्षेत्रज्ञाय विभासिने गोविन्दाय जगत्कर्त्रे जगन्नाथाय योगिने सत्याय सत्यसन्धाय वैकुण्ठायाच्युताय च अधोक्षजाय धर्माय वामनाय त्रिधातवे घृतार्चिसे विष्णवे ते अनन्ताय कपिलाय च विरञ्चये त्रिककुदे ऋग्जजुःसामरूपिणे एकशृङ्गाय च शुचिः स्रवसे शान्तयोनये वृषाकपयरिद्धाय प्रभवे विश्वकर्मणे भूर्भुवः स्वः स्वरूपाय दैत्याग्ने निर्गुणाय च निरञ्जनाय नित्याय हव्ययायाक्षराय च नमस्ते पाहि मामीश शरणागतवत्सल इति स्तुतः स भगवान् शङ्खचक्रगदाधरः आरणेयमुवाचेदं वृषं प्रणतवत्सलः इति श्रीविष्णुस्तोत्रम् श्रीविष्णवे नमः। अथ श्रीबृहस्पतिस्तोत्रम् विनियोगः। अस्य श्रीबृहस्पतिस्तोत्रस्य ग्रत्समदर्शिः अनुष्टुप्छन्दः बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं पाठे विनियोगः। अथ स्तोत्रम् ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमङ्गलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेत् वर्षशतं मर्त्यः पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडासन्तिर्भवेत् गुरोः इति बृहस्पतिस्तोत्रम् श्रीबृहस्पतये नमः। अथ श्रीलक्ष्मीनारायणस्तोत्रम् ॐ सत्यव्रते क्षेत्रललामभूतो वाहासरत्तिरविराजमानः मखिप्रकृष्टो यरसाणि पालै नारायणो यद्विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परिभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीयाः आचार्यवर्या जगते प्रसिद्धाः सत्सम्प्रदायावनबद्धदीक्षाः त्वया प्रदात्ता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं
त्वदीयसेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदि भोग्ये जाने गृहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्टमिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रे जगने प्रविष्टाः द्विजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ते तुष्टे त्वमिहासि भूत्यै नारायणं त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्ष्यसे किम् यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थलीं चापि विभाति सुस्था ततोऽभिजाता वसतो गृहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव कञ्चुत्तराच्चोत्तमतां प्रणीता यज्ञैर्हि सज्जैः किल यायजूकैः अत्रन्ववायान्वयवेद्वदग्र्यैः सुस्वध्वरैरध्वरवेदिदीप्रैः श्रीवादिहंसाम्बुदसूरिवर्य वंसावतंसैः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तो गृहारो यरसाणिपालैः इति श्री लक्ष्मीनारायणस्तोत्रम्। ॐ श्री विष्णवे नमः। अथ श्री विष्णुस्तोत्रम्। सुक उवाच जगद्बीजस्वरूपाय पूर्णाय निवृतात्मने हरये वासुकिस्थाय श्वेतद्वीपनिवासिने हंसाय मत्स्यरूपाय वाराहतनुधारिणे नृसिंहाय ध्रुवेज्याय सांख्ययोगेश्वराय च चतुःसनाय कूर्माय पृथवे स्वसुखात्मने नाभेयाय जगद्धात्रे विधात्रेऽन्तकराय च भार्गवेन्द्राय रामाय राघवाय पराय च कृष्णाय वेदकर्त्रे च बुद्धकल्किस्वरूपिणे चतुर्व्यूहाय वेद्याय ध्येयाय परमात्मने नरनारायणाख्याय सिपिविष्टाय विष्णवे ऋतद्धाम्ने विधाम्ने च सुपर्णाय स्वरोचिसे ऋभवे सुब्रताख्याय सुधाम्ने चाजिताय च विश्वरूपाय विश्वाय सृष्टिस्थित्यन्तकारिणे यज्ञाय यज्ञभोक्त्रे च स्थविष्ठायाणवेऽर्थिने आदित्यसोमनेत्राय सह ओजोबलाय च ईज्याय साक्षिणेजाय बहुर्षीर्षाङ्घ्रिवाहवे श्रीशाय श्रीनिवासाय भक्तिवस्याय सार्ङ्गिणे अष्टप्रवृत्त्यधीशाय ब्रह्मणेऽनन्तशक्तये बृहदारण्यवेद्याय ऋषिकेशाय वेधसे पुण्डरीकनिभाख्याय क्षेत्रज्ञाय विभासिने गोविन्दाय जगत्कर्त्रे जगन्नाथाय योगिने सत्याय सत्यसन्धाय वैकुण्ठायाच्युताय च अधोक्षजाय धर्माय वामनाय त्रिधातवे घृतार्चिसे विष्णवे ते अनन्ताय कपिलाय च विरञ्चये त्रिककुदे ऋग्जजुःसामरूपिणे एकशृङ्गाय च शुचिः स्रवसे शान्तयोनये वृषाकपयरिद्धाय प्रभवे विश्वकर्मणे भूर्भुवः स्वः स्वरूपाय
दैत्याग्ने निर्गुणाय च निरञ्जनाय नित्याय अव्ययायाक्षराय च नमस्ते पाहि मामीश शरणागतवत्सल इति स्तुतः स भगवान् शङ्खचक्रगदाधरः आरणेयमुवाचेदं वृषं प्रणतवत्सलः इति श्रीविष्णुस्तोत्रम्। श्रीविष्णवे नमः। अथ श्रीबृहस्पतिस्तोत्रम्। विनियोगः। अस्य श्रीबृहस्पतिस्तोत्रस्य ग्रत्समदर्शिः अनुष्टुप्छन्दः। बृहस्पतिर्देवता बृहस्पतिप्रीत्यर्थं पाठे विनियोगः। अथ स्तोत्रम्। ॐ गुरुर्बृहस्पतिर्जीवः सुराचार्यो विदाम्बरः वागीशोधिषणो दीर्घस्मश्रुः पीताम्बरो युवा सुधादृष्टिर्ग्रहाधीशो ग्रहपीडापहारकः दयाकरः सौम्यमूर्तिः सुरार्च्यः कुमङ्गलद्युतिः लोकपूज्यो लोकगुरुर्नीतिज्ञो नीतिकारकः तारापतिश्चाङ्गिरसो वेदवेद्यः पितामहः भक्त्या बृहस्पतिं स्मृत्वा नामान्येतानि यः पठेत् आरोगी बलवान् श्रीमान् पुत्रवान् स भवेन्नरः जीवेत् वर्षशतं मर्त्यः पापं नश्यति यः पूजयेत् गुरुदिने पीतगन्धाक्षताम्बरैः पुष्पदीपोपहारैश्च पूजयित्वा बृहस्पतिं ब्राह्मणान् भोजयित्वा च पीडासन्तिर्भवेत् गुरोः इति बृहस्पतिस्तोत्रम्। श्रीबृहस्पतये नमः।